ನಮಸ್ಕಾರ ಭಕ್ತರೇ. ಶ್ರೀ ದುರ್ಗೆ ಮಾತೆ ಹಲವಾರು ರೂಪಗಳನ್ನು ತೆಗೆದುಕೊಂಡಿದ್ದಾರೆ. ಈ ರೂಪಗಳಲ್ಲಿ ಕೆಲವು ರೂಪಗಳು ಸೌಮ್ಯವಾಗಿದ್ದರೆ ಇನ್ನು ಕೆಲವು ರೂಪಗಳು ರುದ್ರವಾಗಿವೆ. ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಶ್ರೀ ಶಂಕರ ದೇವರೇ ಹೇಳಿದ ಶ್ರೀ ರುದ್ರಚಂಡಿತಾಯಿಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ರುದ್ರಚಂಡಿ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿದರೆ ಅನಂತ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ಅನಂತ ಫಲ ಎಂದರೆ ಅಂತ್ಯ ಇಲ್ಲದಷ್ಟು ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಎಂದು. ಅಂದರೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದರೆ ಜೀವನ ಪೂರ್ತಿ ತಾಯಿಯಲ್ಲಿ ಮಾಡಿದ ಪ್ರಾರ್ಥನೆಗಳೆಲ್ಲ ಈಡೇರುತ್ತವೆ ಎಂದು. ಜೊತೆಗೆ ಈ ಮಂತ್ರ ದುರ್ಗತಿ ಹಾಗೂ ತಾಪತ್ರಯಗಳನ್ನು ಕೂಡ ನಾಶ ಮಾಡುತ್ತದೆ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಈ ಶ್ಲೋಕದಲ್ಲಿ ಒಂದು ಮುಖ್ಯವಾದ ವಿಷಯದ ಬಗ್ಗೆ ಹೇಳಲಾಗಿದೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಬಂಧುರಾತ್ಮಾತ್ಮನಸ್ತಸ್ಯ ಯೇನಾತ್ಮೈವಾತ್ಮನಾ ಜಿತಃ ಅನಾತ್ಮನಸ್ತು ಶತ್ರುತ್ವೇ ವರ್ತೇತಾತ್ಮೈವ ಶತ್ರುವತ್. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಯಾವನು ತಾನೇ ತನ್ನನ್ನು, ಅಂದರೆ ಮನಸ್ಸನ್ನು ಗೆದ್ದಿರುವನೋ ಅಂತವನೇ ತನಗೆ ತಾನೇ ಬಂಧುವು. ಅನಾತ್ಮನು, ಅಂದರೆ ಮನಸ್ಸನ್ನು ಜಯಿಸದವನು, ತಾನೇ ತನ್ನ ವೈರಿಯಾಗಿ ವೈರಿಯಂತೆ ವರ್ತಿಸುವನು ಎಂದು. ಭಕ್ತರೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ. ಮಂತ್ರ ಕೇಳುವಾಗ "ಕಾಪಾಡಿ ಚಂಡಿಕಾ ತಾಯಿ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೇಳಿ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. ಚಂಡಿಕಾ ಹೃದಯಂ ನ್ಯಸ್ಯ ಶರಣಂ ಯಃ ಕರೋತ್ಯಪಿ ಅನಂತಫಲಮಾಪ್ನೋತಿ ದೇವಿ ಚಂಡೀ ಪ್ರಸಾದತಃ. चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि। अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। चण्डिका हृदयं न्यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः।